अधिकाञ्चिकेलिलोलैः अखिलागमयन्त्रतन्त्रमन्त्रमयैः अतिशीतं मम मानसम् असमशरद्रोहि जीवनोपायैः नन्दति मम हृदि काचन मन्दिरयन्ति निरन्तरं काञ्चीम् इन्दुरविमण्डलकुचा बिन्दुवियन्नादपरिणता तरुणी शम्पालतासवर्णं सम्पादयितुं भवज्वरचिकित्सां लिम्पामि मनसि किञ्चन कम्पातटरोहि सिद्धभैषज्यम् अनुमितकुचकाठिन्याम् अधिवक्षः पीठमङ्गजन्मरिपोः आनन्ददां भजेताम् आनङ्गब्रह्मतत्त्वबोधिसिराम् ऐक्षिशिपाशाङ्कुशधर हस्तान्तं विस्मयार्हवृत्तान्तम् अधिकाञ्चिनिगमवाचां सिद्धान्तं शूलपाणिशुद्धान्तम् आहितविलासभङ्गीम् आब्रह्मस्तम्भशिल्पकल्पनया आश्रितकाञ्चीमतुलाम् आद्यां विस्फूर्तिम् आद्रिये विद्याम् मूकोऽपि जटिलदुर्गति शोकोऽपि स्मरति यः क्षणं भवतीम् एको भवति स जन्तुः लोकोत्तरकीर्तिरेव कामाक्षी पञ्चदशवर्णरूपं कञ्चन काञ्चिविहारधौरेयं पञ्चशरीयं शम्भोः वञ्चनवैदग्ध्यमूलम् अवलम्बे परिणतवतीं चतुर्धा पदवीं सुधियां समेत्य सौषुम्नीं पञ्चाशदर्णकल्पित पदशिल्पां तां नमामि कामाक्षीम् आदिक्षन्मम गुरुराट् आदिक्षान्ताक्षरात्मिकां विद्यां स्वादिष्टचापदण्डां नेदिष्टामेव कामपीठगताम् तुष्यामि हर्षितस्मर शासनया काञ्चीपुरकृतासनया स्वासनया सकलजगद्भासनया कलितशम्बरासनया प्रेमवति कम्पायां स्तेमवती यतिमनस्सु भूमवती सामवती नित्यगिरा सोमवती शिरसि भाति हैमवती कौतुकिना कम्पायां कौसुमचापेन कीलितेनान्तः कुलदैवतेन महता कुड्मलमुद्रां धुनोतु नः प्रतिभा यूनाकेनापि मिलिद्देहा स्वाहा सहायतिलकेन सहकारमूलदेशे संविद्रूपा कुटुम्बिनी रमते कुसुमशरगर्वसम्पत् कोशगृहं भाति काञ्चिदेशगतं स्थापितम् अस्मिन् कथमपि गोपितम् अन्तर्मया मनोरत्नम्।
दग्धषडद्वारण्यं दरदलितकुसुम्बसंभृतारुण्यं कलये नवतारुण्यं कम्पातटसीम्नि किमपि कारुण्यम् अधिकाञ्चिवर्धमानाम् अतुलां करवाणि पारणाम् अक्ष्णोः आनन्दपाकभेदाम् अरुणिमपरिणाम गर्वपल्लविताम् बाणश्रीनिपाशकार्मुक पाणिममुं कमपि कामपीठगतं येन धरकोणचूडं शोणिमपरिपाकभेदम् आकलये किं वा फलति ममान्यैः बिम्बाधरचुम्बिमन्दहासमुखी संबाधकरी तमसाम् अम्बा जागर्ति मनसि कामाक्षी मञ्चे सदाशिवमये परिशिवमयललितपौष्पपर्यङ्के अधिचक्रमध्यमास्ते कामाक्षि नाम किमपि मम भाग्यम् रक्ष्योऽस्मि कामपीठिलासिकया घनकृपाम्बुराशिकया श्रुतियुवति कुन्दली मणिमालिकया तुहिनशैलबालिकया लीये पुरहरजाये माये तव तरुणपल्लवच्छाये चरणे चन्द्राभरणे काञ्चीशरणे नतार्तिसंहरणे मूर्तिमतिमुक्तिबीजे मूर्ध्नि स्तबकितचकोरसाम्राज्ये मोदितकम्पाकूले मुहुर्मुहुर्मनसि मुमुदिशास्माकम् वेदमयीं नादमयीं बिन्दुमयीं परपदोद्यबिन्दुमयीं मन्त्रमयीं तन्त्रमयीं प्रकृतिमयीं नौमि विश्वविकृतिमयीं पुरमथनपुण्यकोटि पुञ्जितकविलोकसूक्तिरसधाटी मनसि मम कामकोटि विहरतु करुणाविपाकपरिपाटी।